गेयं गीता नाम सहस्रम ध्येयं श्रीपति रूपमजस्रम नेयं सज्जन संगे चित्तम देयं दीनजनाय च वित्तम। श्रीपतिं शक्ति संसक्तिं च सहैव सेवमानाः अयि प्रियाः प्रेक्षकाः शारदीय नवरात्रारंभिकम् अंकं प्रस्तोतुं पुनरागताः वयम्। अयमहं नारायण दत्तः समर्पयन्नस्मि स्वकं सश्रद्धं नमः। श्रियं शक्तिं च समेत्य विद्या वैभवं प्रति अपि समान भावेन दत्तमनस्काः अयि सुहृद्दर्शकाः नारायण दत्तेन सह अत्र उपस्थिता दीप्ति अहं प्रणमामि संस्कृत संसक्तान् सकलानपि जनान्। दीप्तिमयीं प्रणतिं प्रस्तूय वचसि मनसि कर्मणि च सततम् अहिंसा भावं स्थापयन्तः वयं सर्वादौ प्रारभामहे स्वीयात् प्रारम्भिकात् सुभाषित प्रभागात्। कर्मणा मनसा वाचा यदभीक्ष्णं निषेवते तदेवापहरत्येनं तस्मात् कल्याणमाचरेत्। मन, वचन और कर्म से हम लगातार जिस वस्तु के बारे में सोचते हैं वही हमें अपनी ओर आकर्षित कर लेती है। अतः हमें सदा शुभ का चिंतन करना चाहिए। Whatever we constantly think of with mind, word and deed, that attracts us to itself. Therefore, we should always have noble thoughts. शोभनम दर्शकाः सुष्ठु भाषितं हि सुभाषितं। यदि मनसा कर्मणा अपि सुष्ठुत्वं साधयेम वयं तदा तु सर्वत्र प्रसृता स्यात् सुखावहा अहिंसा संयुता च समृद्धिः। आम सा च समृद्धिः भवति साध्या नूनम् अधिकाधिकया अहिंसया एव। यथा उक्तमपि कर्मणा मनसा वाचा सर्वभूतेषु सर्वदा अक्लेशजननं प्रोक्ता त्वहिंसा परमर्षिभिः। तर्हि अधुना कर्मणा मनसा वाचा च वार्ता संग्रहण तत्परतां प्रदर्शयितुम् आगतः अस्ति कालः। अतः अविलम्बं प्रसारयामः इमाः साप्ताहिकीः प्रमुखाः प्रवाहि वार्ताः। प्रधानमंत्री नरेंद्र मोदी उत्तराखण्डे ऋषिकेशस्य भारतीयायुर्विज्ञान संस्थानतः 35 PSA इति चिकित्सकीयानि प्राणवायुसंयन्त्राणि राष्ट्राय समर्पितवान्। 35 राज्येषु अथ केन्द्रशासितप्रदेशेषु PM केयर्स इति योजनान्तर्गतम् एतानि चिकित्सकीय प्राणवायुसंयन्त्राणि स्थापितानि सन्ति। अत्रावसरे प्रधानमन्त्री उक्तवान् यत् एतत् जगतः कस्मै अपि देशाय अकल्पनीयं लक्ष्यम् आसीत्, भारतेन परमेतत् अवाप्तम्। भारतीय वायुसेनायाः 89तमे स्थापनादिवसोपलक्ष्ये गाजियाबादस्य हिण्डन एयरबेस इति विमानस्थात्रे एकः विशेषकार्यक्रमः आयोजितः, यत्र सैनिकाः अद्भुतप्रदर्शनबलेन अदम्यसाहसस्य परिचयं प्रदर्शितवन्तः। वायुसेना प्रमुखः सैनिकप्रयाणं निरीक्षितवान्। अत्रावसरे राष्ट्रपतिना, उपराष्ट्रपतिना, प्रधानमन्त्रिणा च शुभकामना सन्देशाः प्रदत्ताः। कोरोना महामार्याः संकटस्य अनन्तरं भारतीय अर्थव्यवस्थाम् अन्ताराष्ट्रिय मानाङ्काभिकरणानामपि अनुमतिः प्राप्नोति। अन्ताराष्ट्रिय मानाङ्काभिकरणेन मूडीज इत्यनेन भारतस्य आउटलुक इति स्थितिः नकारात्मकस्तरात् स्थिरश्रेण्यां स्थापिता। एतत् संकेतयति यत् जगदिदानीं भारतं प्रति विश्वासं प्रकटयत् अस्ति। रिजर्व बैंकस्य द्वैमासिक मौद्रिक नीतेः घोषणा जाता। रेपो रेट अथ रिवर्स रेपो रेट इति दरद्वये न किमपि परिवर्तनम्। भारतीय रिजर्व बैंकस्य अध्यक्षः शक्तिकान्त दासः उक्तवान् यत् महामारीकाले अर्थव्यवस्थायाः रक्षणाय रिजर्व बैंकेन शतादपि अधिकाः उपायाः कृताः।
शारदीय नवरात्रस्य शुभारम्भः सञ्जातः। अधिदेशं प्रतिष्ठापितेषु प्रसिद्धमन्दिरेषु गृहेषु चापि श्रद्धालवः कलशस्थापनं विहितवन्तः। प्रसिद्धेषु मन्दिरेषु गत्वा मातुः आराधनं विहितवन्तः। स्वास्थ्य समृद्धि सुख शान्त्यै कामनाः कृताः। अत्रोपलक्ष्ये प्रधानमन्त्रिणा देशवासिनः वर्धापिताः। डीडी नेशनल वाहिन्यां फीचर फिल्म इति विभिन्न गतिविधिख्यापकस्य रामलला चलच्चित्रस्य प्रसारणं प्रारब्धम्। चलच्चित्रमेतत् दशहरा पर्व प्रभृति प्रतिदिनं सायं 4 वादने प्रसारणं भविष्यति। एतत् चलच्चित्रं रामानन्दसागरस्य रामायणे आधारितानां चलच्चित्राणां शृङ्खलायां प्रथमम् अस्ति। विविध घटनाक्रमाणां संसारं समीक्ष्य एकैकं समृद्धिद्वारमपि भवति उद्घटितम्। सत्यं तावत् समृद्धि प्रापणाय योजनानां संसारं समीक्षामहे चेत् प्रधानमन्त्री आवास योजनां कः न जानीयात्। आम्, सर्वे एव भारतीयाः एताम् आवास निर्माणपरां विशेषयोजनां जानीयुः। एतद्द्वारा तु तेभ्यः आवास व्यवस्था सम्पाद्यते ये आर्थिकदृशा सहायतां प्राप्तुकामाः अवलोक्यन्ते। सा च सहायता न केवलं ग्रामं यावत् अपि तु नगरं यावत् अपि अस्ति जनैः प्राप्यमाणा। तर्हि आयान्तु जानीमः ससंस्कृतं प्रधानमन्त्री आवास योजना विशेष विषये। भोजनं वस्त्रं गृहञ्चेति सर्वेभ्यः मूलभूत आवश्यकतासु वर्तते अन्यतमम्। कस्यापि निर्धनस्य स्वीयं गृहं भवेत् इति स्वप्नं कियत् महत्त्वपूर्णं भवति, अथ च तत्पूर्त्यवसरे कियान् आनन्दः जायते, एतत् सर्वम् एतदाकृतिभिः ज्ञातुं शक्यते। निर्धनेभ्यः, वञ्चितेभ्यः, शोषितेभ्यश्च स्वीय गृहम् इति स्वप्नं सम्पूरयितुं नरेन्द्र मोदी प्रशासनम् अस्य शताब्दस्य 14 वर्षेभ्यः अस्ति कटिबद्धम्। अचिरमेव लखनऊ नगरे यदा प्रधानमन्त्री मोदी 75,000 संख्याकेभ्यः जनेभ्यः गृहं निर्मीय समार्पयत्, तदा अयं संकल्पः इतोपि सुदृढो जातः। प्रधानमंत्री आवास योजना के तहत देश में जो करीब 3 करोड़ घर बने हैं, आप उनकी कीमत का अंदाज लगा दीजिए। ये लोग अब लखपति हैं। 3 करोड़ पक्के घर बनाकर हमने गरीब परिवारों का सबसे बड़ा सपना पूरा किया। प्रधानमंत्री आवास योजनान्तर्गतं कोऽपि गृहविहीनः लाभं प्राप्तुं शक्नोति यस्य वार्षिकायः 3 लक्षतो न्यूनः अस्ति। एतदर्थं 2.5 लक्षरूप्यकाणां राशिः प्रदीयते। अयं राशिः मासदेयत्रये प्रदीयते। तदनु प्रथमे मासदेये 50,000 रूप्यकाणां राशिः, द्वितीये मासदेये 2.5 लक्षरूप्यकाणां राशिः, तृतीये मासदेये 50,000 रूप्यकाणां राशिः प्रदीयते। आहत्य 2.5 लक्षरूप्यकाणां साहाय्यराशिषु 1 लक्षरूप्यकाणि राज्यप्रशासनं प्रददाति। तत्रैव 2.5 लक्षरूप्यकाणाम् अनुदानं केन्द्रप्रशासनं ददाति। भारतप्रशासनद्वारा प्रधानमन्त्री आवास योजनेयं अत्यधिकधनयुतानां गृहाणाम् अपेक्षया सामान्यजनेभ्यः अल्पमूल्ये एव गृहप्रदानम् उद्दिश्य प्रारब्धा अस्ति। अवधेयं यत् अस्याः योजनायाः लक्ष्यं 22,200 यावत् महात्मगान्धिनः 150तमे जन्मशताब्द्यवसरे अशेषे हि देशे सर्वेभ्यः परिवारेभ्यः सुदृढगृहाणि निर्मीय गृहप्रदानसौविध्यपरस्य उद्देश्यस्य पूर्तिम् अस्ति। वार्तावली वृत्तं डीडी न्यूज़। सम्यक्। संस्कृत प्रस्तुति माध्यमेन अद्यतन्यः अपि सामग्र्यः नूनं सरलतया प्रस्तोतुं शक्यन्ते एव। उचितम् अभिहितं भवत्या। अयि प्रविधिक्षेत्रीयाः अन्ये अपि पटुदर्शकाः जानीयुः भवन्तः यत् प्रविधिं प्रयुज्य संस्कृतं प्रस्तोतुं प्रयासः तु दशकद्वयतः अपि अधिकसमयतः अस्ति आरब्धः।
दर्शकाः तत्रापि प्रविधिक्षेत्रे संस्कृतम् उपस्थापयितुम् अवश्यं सङ्गणकस्य स्थानम् अतीव महत्वास्पदम् इति उच्यते एव। अत एव संस्कृताधृतं सङ्गणकभाषाविज्ञानम् अथ सङ्गणकाधृतं च कियत् संस्कृतशास्त्रम् इत्यस्मिन् विषये चर्चां विधातुम् आहूता अस्ति अद्य अध्यन्तर्जालं संस्कृतसङ्गणकयोः कार्यक्षेत्रे सुलग्ना मृदुभाषिणी प्रोफेसर अम्बा कुलकर्णी वर्या। आधुनिक पारंपरिक भेदद्वये प्रविभक्ते संस्कृत संगणक शास्त्रद्वय वर्गे यैः महनीयैः जनैः अस्ति कृतः क्रियमाणः च सततं प्रयासः तेषु एव प्रतिभाशालिनी सदैव श्रमोन्मुखा च राजते हैदराबाद विश्वविद्यालये आचार्यपदासीना प्रोफेसर अम्बा कुलकर्णी वर्या, यया IIT इत्यादिभ्यः संस्थाभ्यः प्रविधिपाटवं समर्ज्य ततः यथारुचि संस्कृतज्ञानं च सम्प्रयुज्य सङ्गणकभाषाविज्ञानाश्रितं शोधकार्यं सम्पादितम्। अद्य एतया एव प्रविधिप्रवीणया विशिष्टसंस्कृतसेवाव्रतिसम्मानेन अलङ्कृतया स्वनामधन्यया च प्रोफेसर अम्बा कुलकर्णीवर्यया सह साधयामः संस्कृतसङ्गणकसम्पोषकं संवादविशेषम्। महोदये, अत्र भवत्याः स्वागतम् अस्ति। महोदये, जनश्रुतिः अस्ति यत् संस्कृतं सङ्गणकाय उपयुक्ततमा भाषा अस्ति। नासा इत्येषा संस्था अपि आर्टिफिशियल् इंटेलिजेंस इत्येतस्मिन् क्षेत्रे संस्कृतस्य प्रयोगं करोति। एतत् सन्दर्भे भवत्याः किं मतम्? This particular thing is, I think you are referring to Rick Briggs' article, which appeared in 1985 in AI magazine. And there Rick Briggs has very clearly mentioned that it is the knowledge representation, not Sanskrit language, but the knowledge representation that is followed using the Navya Nyaya technical language, which was a special language designed for unambiguous communications. So that language he is referring to. And what he has pointed out there is that the language, technical language of Navya Nyaya can be used, or the method that is being used for the Shabda Bodha, that is the representation of the knowledge that arises out of the verbal communication, that to represent that the Navya Nyaya technical language is used, and that representation has very much similarity, or it is very much similar to the knowledge representation techniques that are used, or knowledge representation methods that are used in the West. So it is the technical language of Navya Nyaya and the way the Shabda Bodha is expressed, which is more relevant for computers and not the Sanskrit language. भवती पाणिनीय व्याकरणस्य परम्परायाः प्रासंगिकतां नेचुरल लैंग्वेज प्रोसेसिंग इत्येतस्यै प्रणाल्यै प्रतिपादयति। एतत् सन्दर्भे अस्मत् दर्शकान् बोधयतु, सहैव एतस्याः प्रणाल्याः अनुप्रयोगम् अपि दर्शयतु। So on one hand we have this Panini's grammar, on the other hand we have the Mimamsa Shastra. Mimamsakas, they were very much interested in understanding the Vedic texts. So in order to understand the Vedic texts, which are again a string of letters, that's it. And you need to now understand them. In order to understand, you need to split them into words, because it is a Sanhita Patha. You need to identify the word boundaries, or you need to identify the sentence boundaries. You need to know what is the relation of one sentence with another, and so on. So whole theory has been developed for this by the Mimamsakas. And this theory is known as the theory of Shabda Bodha. Later on, Naiyayikas and Vaiyakaranas also joined with them, and we have now 3 schools of the theories of Shabda Bodha. So while Panini's grammar deals with the generation process, that is how the thoughts get converted into a language string,
The theories of Shabdabodha do the reverse. They help us in understanding how a given string of letters provides us the meaning. So the whole process, the to and fro process, is covered by these two Shastras. On the one hand, we have Panini's grammar, on the other hand, we have the theories of Shabdabodha. These are complementary to each other. And these two theories together form one system, a system for understanding, for language processing. The processing involves both generation and analysis, and we have two different theories here, or Shastras. So now these two Shastras, for developing any technology, you need good base in the Shastras, sciences. And here we have these Shastras, which are very much useful for communication purpose, understanding the language communication. And with this advent of technology, computer technology, now computers are able to process the languages. Computers are processing the languages. So we have this language technology that is being developed for the computers. For this technology, the Shastras that are needed, and we should be very proud that it's only India which has produced all these Shastras. No other civilization has produced such deep insights into the language communication. And moreover, as all of us know, Mimamsakas, they don't believe, they say that Vedas are apaurushaya. That means the sciences, the Shastra that they have developed, they are objective in nature. And once we have such a Shastra which does not depend on any subjective influences, naturally these are very much useful for computation purpose, for building the technology. And that is how our Shastras, both the Panini's grammar as well as the theories of verbal cognition, are useful for language communication, or for processing the languages, natural languages, through computers. So here you see the website of our university, the Department of Sanskrit Studies. We have developed a Sanskrit computational toolkit by name Samsadhani. And here there are several tools that are available. One of them is e-readers, where the already analyzed Sanskrit texts such as Sankshepa Ramayanam, Bhagavad Gita, Shishupala-vadam, they are available. For example, you want to understand the shloka. We have this Bhagavad Gita shloka, Drushtva tu Pandavanikam Vyudham Duryodanastada Acharyam Upasangamya Raja Vachanam Ubravit. Yes. So here we now I feed in this to the machine, and machine produces an output which says, which gives you the analysis of each of the word. Say, for example, Drushtva, this is a Tvanta Avyaya. Similarly, Acharyam, it is the Pullinga Dvitya Ekavachana form of Acharya, and so on. And not only that, it also gives you the complete analysis of the shloka, which says that Abravit is the verb, Vachanam is the karma, Drushtva is related to Abravit by Purvakala Sambandha, Pandavanikam is the karma for Drushtva, Duryodhana is the karta for Abravit. So now we know from this graph, we can understand what is the meaning of the sentence. This is the Shabdabodha. We have represented it through a diagram. This is called a dependency tree in modern linguistics or in computational parlance. Once we have such a pictorial representation available or such analysis available, that analysis can be used to translate it into another language. महोदये, भवती पिंगलाचार्यस्य छन्दश्शास्त्रे कृतभूरि परिश्रमा स्वकीय कार्यविषये छन्दश्शास्त्रस्य वैशिष्ट्यविषये च अस्मान् बोधयतु. What actually attracted me from Chandashastra is the 8th chapter. In the 8th chapter of Chandashastra, there are some 15 to 20 sutras, and these sutras are related to mathematics, the concepts in mathematics.
So decimal to binary conversion or binary to decimal conversion, or even the combinatorics, all such concepts are there, or there are algorithms, I should say. Algorithm is a step-by-step procedure to arrive to solve any problem. So these are algorithms or something like programs which are given by Pingala in the form of sutras. Just to give one example for decimal to binary, he gives two sutras, Lardhe Saike Ga, that's it. And this tells us how to convert from decimal to binary. And such algorithms are studied in engineering colleges or now in 11th or 12th standard by students. So I think we should introduce these sutras to these students so that they can memorize them, because these are very small, and they can use these sutras for generating or for writing down the algorithm, etc. महोदये, संस्कृतम् अधिकृत्य संगणकीय भाषा विज्ञान क्षेत्रे कार्यं कर्तुम् इच्छन्तः ये युवजनाः सन्ति, तेभ्यः भवती नूनं प्रेरिका एव। कृपया तेषां मार्गदर्शनं करोतु। Well, I am so happy that, yes, there are several students who are interested in working in this area, in this field. So for them, I will give first advice is computer programming, second is linguistics. Some background in mathematics would be good, because machine learning, algorithms, etc. if you want to use, then there is a lot of statistics, mathematics, etc. So you should equip yourself with all these things. Now you will say, the Sanskrit students, how they can equip with all these things when they are in the Sanskrit colleges. I would say that if somebody knows Panini very well, he knows programming very well. So he can then understand the programs very easily with maybe 2 or 3 hours of some introduction to programming. He doesn't need much introduction. And this I have experienced with my students. My students who are very good in Panini, they can write their own programs. They can learn programming languages very easily, effectively. And they can do better jobs than computer programmers, let me tell you. Second part, mathematics. Yes, it will be a bit difficult for them to understand mathematics or statistics, but then nowadays there are many courses, open courses available for data sciences. I think those students who are really interested in making career in computational linguistics, doing research in computational linguistics, the Sanskrit students, should also go for such online courses on data science, etc., so that they know what kind of machine learning approaches are being used, and they can think, they can equip themselves in a better way. भवत्या संस्कृत संगणक विषये एवं विचाराः प्रकटिताः। भवत्यै धन्यवादाः। नमस्ते। साधु आधुनिकाः पारम्परिकाः च संस्कृतानुरागिणः नूनम् अनया संस्कृत संगणक सम्बद्धया चर्चया लाभान्विताः भवेयुः। न केवलया संस्कृत संगणक संबद्धया चर्चया एव, अपितु गीतानुवादादि प्रकल्पैः अपि संस्कृतानुरागिणः निस्संशयं भवन्ति लाभान्विताः। यथावसरं साधु स्मारितं भवता दर्शकाः तर्हि मनोरञ्जनपूर्वकं संस्कृतम् अधिकं ज्ञातुं नूनं गीतानुवादमपि ध्यायन्तु भवन्तः। तदर्थं तु एतत् क्रमिकं चलचित्रीय गीतं यथाक्रमं वयं सर्वान् स्मारयामः। प्रिय प्रेक्षकाः, एतस्य गीतस्य यथाशुद्धम् अनुवादम् अत्र प्रदर्श्यमानं दिनाङ्कं यावत् अर्थात् दिनद्वयाभ्यन्तरे यथारुचि अधिकसंख्यायां प्रेषयन्तु। तदनु अग्रिमे सप्ताहे अर्थात् वार्तावल्याः अभिनवे अंके गीतानुवादस्पर्धायाः विजेतृनामोद्घोषः करिष्यते। दर्शकाः, अधुना तु समागता एतदङ्कीया समापनवेला।
पुनरागमिष्यामः वयम् अभिनवम् अङ्कम् आदाय। तावत् शारदीये नवरात्रक्रमे भवन्तु सर्वे भक्तिभावे हि मग्नाः सन्तु सादरं प्रणतयः शक्तये अयि शक्तिलग्नाः। वन्दे वाञ्छितलाभाय वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनी